Spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Om. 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 Om Shri Ganeshaya Namaha. Om Shri Saraswatyai Namaha. Om Shri Gurubhyo Namaha. Samasta Jana Kalyane Niratam Karunamayam Namami Chinmayam Devam Sadgurum Brahmavidvaram Sadgurum Brahmavidvaram Yo Antah Pravishya Mama Vacham Imam Prasuptam Sanjeevayatya Khila Shakti Dharasvadhamna अन्यांशहस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् प्राणान्नमो भगवते पुरुषाय तुभ्यम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने आपदामपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम् पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Valmiki Ramayana session. Valakanda, 56 sargas we have done. Let's march forward with 57, which we will complete quickly. And then we will also complete 58 is the target. And if we can start 59, that's a blessing. No problem in aiming higher. Balama, let's start with you and others. Please volunteer. Number 57. Tatas santapta hridayaha. ततः सन्दप्तहृदयसमराम् Santapta hridayaha. ततः सन्दप्तहृदयः Correct. Smaran nigrahamaatmanaha. स्मरन् निग्रहमहात्मना Vinishvasya vinishvasya. विनिस्पस्य कृतवैरो महात्मना कृतवैरो महात्मना तथा सन्तापहृदयः स्मरन् निग्रहमात्मना विनिस्वस्य कृतवैरो महात्मना दक्षिणां दिशं गत्वा दक्षिणां दिशं गत्वा महिष्या सह राघव महिष्या सह राघवा तताप परमं घोरम् तताप परमं घोरम् विश्वामित्रो महातपाः विश्वामित्रो महातपः स दक्षिणां दिशं गत्वा महिष्या सह राघव तताप परमं घोरम् विश्वामित्रो महातपः. Sighing deeply again and again, his heart being distressed at the thought of his discomfiture at the hands of Vasishtha, the celebrated Vishwamitra, who had made enemies with an exalted soul like Vasishtha, then proceeded to the southern quarter with his principal queen and embarked as a great ascetic on course of most severe austerities, O scion of Raghu. ततः सन्तप्तहृदयः स्मरन् निग्रहमात्मनः विनिश्वस्य
कृतवैरो महात्मना स दक्षिणां दिशं गत्वा महिष्या सह राघव तताप परमं घोरं विश्वामित्रो महातपाः फलमूलाशनोदान्तः फलमूलाञ्छनोच्छान्तः चचार परमन्तपः चसारसु महात्तपः अर्थास्य जज्ञिरे पुत्राः प्रसादस्य जिग्रे पुत्रः सत्यधर्मपरायणाः सत्यधर्मपरायणाः फल हविष्मन्दो sorry, yes, go ahead. again Yes. फलमूलाचनो सन्तासः सन्तास चचार दन्तः शान्तः दन्तः कान्तः चचार महातपः अदास्य जिग्रे पुत्रः जज्ञिरे सत्यधर्मपरायणः okay. अदास्य जिग्रे जज्ञिरे सा जिग्रे okay, fine. असाध्य जिग्रे पुत्रः सत्यधर्मपरायणः okay. हविष्पन्दो मधुष्पन्दः हविष्यन्तो मधुष्यन्तः पन्दः you have मधुष्यन्तो year is not there. Havishpanda. महष्यन्तो Okay, fine. दृढनेत्रो महारथः दृढनेत्रो महारथः पूर्णे वर्षसहस्रे तु पूर्णे वर्षसहस्रे तु ब्रह्मालोकपितामहाः ब्रह्मालोकपितामहाः sorry ब्रह्मालोकपितामहः ब्रह्मलोकोपितामहः महाः महः हविष्यन्तो मधुष्यन्तो दृढनेत्रो महारथः पूर्णे वर्षसहस्रे तु ब्रह्मलोकमिह पितामहः अब्रवीन् मधुरं वाक्यम् विश्वामित्रं विश्वामित्रं तपोधनं पिताराजर्षि okay. तपोधनं जिताराजर्षिलोकास्ते जितारो राजर्षि लोकस्ते तपसा कुजितात्मजाम् अब्रवीन् मधुरं वाक्यं विश्वामित्रं तपोधनं जिता राजर्षि लोकस्ते तपसा कुशितात्मजाम् कुशिकात्मजा. Thank you, Balamma. First 5 verses. Okay, living on fruits and roots alone, and with his mind and senses fully controlled, he practiced austerities of high order. Immediately after his commencing the course of his austerities were born to him 4 sons, devoted to truthfulness and virtue: Havishpanda, Madhushpanda, Dridhanetra, and Maharatha by name. On the completion of 1,000 years of Brahma, the progenitor of the universe, actually appeared and addressed the following sweet words to Vishwamitra, who was rich in asceticism. The worlds attained by royal sages have been won by you through ascesis, O son of Kushika. Gadhi. Phalamoolashanodantah chachara paramantapah अथास्य जज्ञिरे पुत्राः सत्यधर्मपरायणाः हविष्पन्दो मधुष्पन्दः दृढनेत्रो महारथः पूर्णे वर्षसहस्रे तु ब्रह्मालोकपितामहः
अब्रवीन् मधुरं वाक्यं विश्वामित्रं तपोधनं जिता राजर्षिलोकास्ते तपसा कुशिकात्मज. Lalita, no? Sorry, Mikhelaji's hand was there, but anyways, doesn't matter. I'll take you. अनेन तपसा त्वां हि अनेन तपसा त्वां हि राजर्षिरिति विद्महे राजर्षिरिति विद्महे एवमुक्त्वा महातेजा एवमुक्त्वा महातेजा जगाम सह दैवतैः. जगाम सह दैवतैः. Continue till the whole paragraph. त्रिविष्टपं ब्रह्मलोकम् त्रिविष्टपं ब्रह्मलोकम् लोकानां परमेश्वरः लोकानां परमेश्वरः विश्वामित्रोऽपि तच्छ्रुत्वा विश्वामित्रोऽपि तच्छ्रुत्वा क्रिया किञ्चिदवाङ्मुखः क्रिया किञ्चिदवाङ्मुखः दुःखेन महताविष्टः दुःखेन महताविष्टः मन्युरिदमब्रवीत्. समन्युरिदमब्रवीत् तपश्च सुमहत्तप्तम् तपश्च सुमहत्तप्तम् राजर्षिरिति मां विदुः. राजर्षिरिति मां विदुः. देवासर्षिगणाः सर्वे देवासर्षिगणाः सर्वे नास्ति मन्ये तपः फलम्. नास्ति मन्ये तपः फलम्. एवं निश्चित्य मनसा एवं निश्चित्य मनसा भूय एव महातपाः भूय एव महातपाः तपश्चचार धर्मात्मा तपश्चचार धर्मात्मा काकुत्स्थ परमात्मवान्. काकुत्स्थ परमात्मवान्. एतस्मिन्नेव काले तु एतस्मिन्नेव काले तु सत्यवादी जितेन्द्रियः सत्यवादी जितेन्द्रियः त्रिशङ्कुरिति विख्यातः त्रिशङ्कुरिति विख्यातः इक्ष्वाकुकुलवर्धनः इक्ष्वाकुकुलवर्धनः तस्य बुद्धिः समुत्पन्ना तस्य बुद्धिः समुत्पन्ना यजेयमिति राघव. यजेयमिति राघव गच्छेयं स्वशरीरेण गच्छेयं स्वशरीरेण देवतानां पराङ्गतिम्. देवतानां परां गतिम्. वसिष्ठं स समाहूय वसिष्ठं समाहूय कथयामास चिन्तितम्. कथयामास चिन्तितम्. one more. अशक्यमिति चाप्युक्तः अशक्यमिति चाप्युक्तः वसिष्ठेन महात्मना वसिष्ठेन महात्मना प्रत्याख्यातो वसिष्ठेन प्रत्याख्यातो वसिष्ठेन स ययौ दक्षिणान् दिशम्. स ययौ दक्षिणान् दिशम्. अनेन तपसा त्वं हि राजर्षिरिति विद्महे एवमुक्त्वा महातेजा जगाम सह दैवतैः त्रिविष्टपां ब्रह्मलोकम् लोकानां परमेश्वरः विश्वामित्रोऽपि तच्छ्रुत्वा प्रिया किञ्चिदवाङ्मुखः दुःखेन महताविष्टः समन्युरिदमब्रवीत्
तपश्च सोऽहतप्तं राजर्षिरिति मां विदुः देवास्सर्षिगणाः सर्वे नास्ति मन्ये तपः फलम् एवं निश्चित्य मनसा भूय एव तपश्चचार धर्म काकुत्थ परमात्मवान् एतस्मिन्नेव काले तु सत्यवादी जितेन्द्रियः त्रिशङ्कुरिति विख्यातः इक्ष्वाकुकुलवर्धनः तस्य बुद्धिः समुत्पन्ना यजेयमिति राघव गच्छेयं स्वशरीरेण देवतानां पराङ्गतिम् वसिष्ठं समाहूय कथयामास चिन्तितम् अशक्यमिति युक्तः वसिष्ठेन महात्मना प्रत्याख्यातो वसिष्ठेन स ययौ दक्षिणां दिशम् Through these asceses, we undoubtedly recognize you as a royal sage. Saying so, the exceptionally glorious Brahma, the Caesarean lord of all the worlds, returned along with the gods that had accompanied him to paradise, Indra's heaven, en route to Brahmaloka, the highest heaven, his own realm. Filled with great agony to hear the aforesaid compliment, and with his face downcast a bit through shame, Vishwamitra too spoke to himself in a mood of dejection as follows. Even though most severe austerities have been practiced by me, all the gods, including the hosts of rishis, recognize me only as a royal sage and not as a brahmana as desired by me. I therefore think that brahmanhood is not the reward for my austerities. Something more is required for attaining the status of brahmana. Having concluded thus in his mind, the great ascetic Vishwamitra, whose mind was given to piety, O scion of Kapustha, and who was a great restraint, commenced his austerities anew. At this very time, a king who heightened the glory of Ikshvaku's race and was widely known by the name of Trishanku, nay, who ever spoke the truth and had fully controlled his senses, took it to his head, O scion of Raghu, to undertake a sacrifice and thereby ascend bodily to paradise, the highest realm of gods. Summoning Vasishtha, he revealed his mind to him. He was, however, told by the mighty Vasishtha that it was not possible to conduct such a sacrifice. Repulsed by Vasishtha, he proceeded to the southern quarter. अनेन तपसा त्वां हि राजर्षिरिति विद्महे एवमुक्त्वा महातेजा जगाम सह दैवतैः त्रिविष्टपं ब्रह्मलोकं लोकानां परमेश्वरः विश्वामित्रोऽपि तच्छ्रुत्वा ह्रिया किञ्चिदवाङ्मुखः दुःखेन महताविष्टः समन्युरिदमब्रवीत् तपश्च सुमहत्तप्तं राजर्षिरिति मां विदुः देवासर्षिगणाः सर्वे नास्ति मन्ये तपः फलम् एवं निश्चित्य मनसा भूय एव महातपाः तपश्चचार धर्मात्मा काकुत्स्थ परमात्मवान् एतस्मिन्नेव काले तु सत्यवादी जितेन्द्रियः त्रिशङ्कुरिति विख्यातः इक्ष्वाकुलवर्धनः तस्य बुद्धिः समुत्पन्ना यजेयमिति राघव गच्छेयं स्वशरीरेण देवतानां पराङ्गतिं वसिष्ठं स समाहूय कथयामास चिन्तितम् अशक्यमिति चाप्युक्तः वसिष्ठेन महात्मना प्रत्याख्यातो वसिष्ठेन स ययौ दक्षिणां दिशम्. निखिलजी. So you can do three verses and complete the chapter. ततस्तत्कर्म सिद्ध्यर्थम ततस्तत्कर्म सिद्ध्यर्थम ततस्तत्कर्म सिद्ध्यर्थम पुत्रांस्तस्य गतो नृपः वासिष्ठा दीर्घतपसः
वासिष्ठादीर्घतपसः यत्र हिते तपो यत्र हिते पिरे तपो यत्र हि ते पिरे त्रिशङ्कुस्तु महातेजाः त्रिशङ्कुस्तु महातेजाः शतं परमभास्वरम् शतं परमभास्वरम् वसिष्ठपुत्रान् ददृशे वसिष्ठपुत्रान् ददृशे तप्यमानान् मनस्विनः तप्यमानान् मनस्विनः सोऽभिगम्य महात्मानः सोऽभिगम्य महात्मानः सर्वानेव गुरोः सुतान् सर्वानेव गुरोः सुतान् अभिवाद्यानुपूर्वेण अभिवाद्यानुपूर्वेण प्रिया किञ्चिदवाङ्मुखः प्रिया किञ्चिदवाङ्मुखः ततस्तत्कर्मसिद्ध्यर्थं पुत्रांस्तस्य गतो नृपः वसिष्ठादीर्घतपसः तपो यत्र हि ते पिरे त्रिशङ्कुस्तु महातेजाः शतं परमभास्वरं वसिष्ठपुत्रान् ददृशः तप्यमानान् मनस्विनः सोऽभिगम्य महात्मानः सर्वानेव गुरोः सुतान् अभिवाद्यानुपूर्वेण प्रिया किञ्चिदवाङ्मुखः For the accomplishment of the said purpose, the king then sought Vasishtha's sons at the place where they were actually leading an austere life, engaged as they were in prolonged course of austerities. The exceptionally glorious Trishanku beheld from a distance the 100 high-minded and supremely resplendent sons of Vasishtha practicing austerities. We didn't see it. We should have completed that verse. I didn't see that. Can you say that verse? Abravit sa mahatmanaha अब्रवीत् स महात्मानः सर्वानेव कृताञ्जलिः सर्वानेव कृताञ्जलिः शरणं वः प्रपन्नोऽहम् शरणं वः प्रपन्नोऽहम् शरण्यान् शरणं गतः शरण्यान् शरणं गतः अब्रवीत् स महात्मानः सर्वेणैव कृताञ्जलिः शरणं वः प्रपन्नोऽहम् शरण्यान् शरणं गतः. Approaching and greeting in order of seniority all the high-souled sons of Vasishtha, his family preceptor, with his face downcast, a bit through the shame of his having been repulsed by his preceptor, he submitted with folded hands to all those exalted souls as follows. Though resorted to by others as a protector, I have sought you as my refuge, capable as you are of affording protection to others. ततस्तत्कर्म सिद्ध्यर्थं पुत्रांस्तस्य गतो नृपः वासिष्ठादीर्घतपसः तपो यत्र हिते पिरे त्रिशङ्कुस्तु महातेजाः शतं परमभास्वरं वसिष्ठपुत्रान् ददृशे तप्यमानान् मनस्विनः सोऽभिगम्य महात्मानः सर्वानेव गुरोः सुतान् अभिवाद्यानुपूर्वेण धिया किञ्चिदवाङ्मुखः अब्रवीत् स महात्मानः सर्वानेव कृताञ्जलिः शरणं वः प्रपन्नोऽहम् शरण्यान् शरणं गतः. Complete all the 5. Complete the chapter. प्रत्याख्यातो हि भद्रं वः प्रत्याख्यातो हि भद्रं वः वसिष्ठेन महात्मना वसिष्ठेन महात्मना यष्टुकामो महायज्ञम् यष्टकामो महायज्ञम् तदनुज्ञातुमर्हथ तदनुज्ञातुमर्हथ गुरुपुत्रानहं सर्वान् गुरुपुत्रानहं सर्वान् नमस्कृत्य प्रसादये नमस्कृत्य प्रसादये शिरसा प्रणतो याचे शिरसा प्रणतो याचे ब्राह्मणांस्तपसि स्थितान् ब्राह्मणांस्तपसि स्थितान् ते मां भवन्तः सिद्ध्यर्थम् ते मां भवन्तः सिद्ध्यर्थम्
याजयन्तु समाहिताः याजयन्तु समाहिताः सशरीरो यथाहं वै सशरीरो यथाहं वै देवलोकमवाप्नुयाम् देवलोकमवाप्नुयाम् प्रत्याख्यातो वसिष्ठेन प्रत्याख्यातो वसिष्ठेन गतिमन्यान्तपोधनाः गतिमन्यान्तपोधनाः गुरुपुत्रानृते सर्वान् गुरुपुत्रानृते सर्वान् नाहं पश्यामि काञ्चन नाहं पश्यामि काञ्चन इक्ष्वाकूणां हि सर्वेषाम् इक्ष्वाकूणां हि सर्वेषां पुरोधाः परमागतिः पुरोधाः परमागतिः तस्मादनन्तरं सर्वे तस्मादनन्तरं सर्वे भवन्तो दैवतं मम भवन्तो दैवतं मम ॐ तत्सत् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये वाल्मीकीये आदिकाव्ये बालकाण्डे सप्तपञ्चाशः सर्गः हरि ओम् तत्सत् बालकाण्डे सप्तपञ्चाशः सर्गः हरि ओम् तत्सत् प्रत्याख्यातो हि भद्रं वः वसिष्ठेन महात्मना यष्टुकामो महायज्ञं तदनुज्ञातुमर्हथ गुरुपुत्रानहं सर्वान् नमस्कृत्य प्रसादये शिरसा प्रणतो वाचे ब्राह्मणास्तपसि स्थितान् ते मां भवन्तः सिद्ध्यर्थं याजयन्तु समाहिताः सशरीरो यथाहं वै देवलोकमवाप्नुयाम् प्रत्याख्यातो वसिष्ठेन गतिमन्यान्तपोधनाः गुरुपुत्रानृते सर्वान् नाहं पश्यामि काञ्चन इक्ष्वाकूणां हि सर्वेषां पुरोधाः परमागतिः तस्मादनन्तरं सर्वे भवन्तो दैवतं मम ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे सप्तपञ्चाशः सर्गः हरि ओम् तत्सत् May God bless you. Though refused by the high soul Vasishtha, your father, I am still desirous of performing a great sacrifice with the object of bodily ascending to heaven. Be pleased, therefore, to grant me leave to do so. Saluting all my preceptor's sons, I hereby seek your favor and fallen prostrate touching the ground with my head, I implore the Brahmanas in your person devoted to austerities. As such, may you help me with a concentrated mind in performing a sacrifice for the accomplishment of my purpose, so that I may attain to the realm of gods in my embodied state. Having thus repulsed by Vasishtha, O sages rich in asceticism, I do not find any resort other than you all, the sons of my preceptor. The family priest, in the person of Vasishtha indeed, has been the supreme. Resort to all the sons of Ikshvaku. Next to him, you all are a deity to me. Thus ends the canto 57 in Balakanda of the glorious Ramayana of Valmiki, the work of a rishi and the oldest epic. प्रत्याख्यातो हि भद्रं वः वसिष्ठेन महात्मना यष्टुकामो महायज्ञं तदनुज्ञातुमर्हथ गुरुपुत्रानहं सर्वान् नमस्कृत्य प्रसादये शिरसा प्रणतो याचे
ब्राह्मणांस्तपसि स्थितान् ते मां भवन्तः सिद्ध्यर्थम् याजयन्तु समाहिताः स शरीरो यथाहं वै देवलोकमवाप्नुयाम् प्रत्याख्यातो वसिष्ठेन गतिमन्यान्तपोधनाः गुरुपुत्रानृते सर्वान् नाहं पश्यामि काञ्चन इक्ष्वाकूणां हि सर्वेषां पुरोधाः परमागतिः तस्मादनन्तरं सर्वे भवन्तो दैवतं मम ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिहे आदिकाव्ये बालकाण्डे 57 सर्गः। हरि ओम् तत्सत्। श्री सीतारामचन्द्रार्पणमस्तु। Excellent. So with his immense krupa, we've completed this. We'll just march into the next chapter. That is the 24 verses. We have 4 of you, 6 verses per person. Sachit. So you can do all 6 and then pause. ततस्त्रिशङ्कोर्वचनम् ततस्त्रिशङ्को वचनम् श्रुत्वा क्रोधसमन्वितम् श्रुत्वा क्रोधसमन्वितम् ऋषिपुत्रशतं राम ऋषिपुत्रशतं राम राजानमिदमब्रवीत् राजानमिदमब्रवीत् प्रत्याख्यातोऽसि दुर्मेधः प्रत्याख्यातोऽसि दुर्मेधः गुरुणा सत्यवादिना गुरुणा सत्यवादिना तं कथं समतिक्रम्य तं कथं समतिक्रम्य शाखान्तरमुपेयिवान् शाखान्तरमुपेयिवान् इक्ष्वाकूणां हि सर्वेषाम् इक्ष्वाकूणां हि सर्वेषां पुरोधाः परमागतिः पुरोधाः परमागतिः न चातिक्रमितुं शक्यम् न चातिक्रमितुं शक्यम् वचनं सत्यवादिनः वचनं सत्यवादिनः अशक्यमिति सोवाच अशक्यमिति सोवाच वसिष्ठो भगवान् ऋषिः वसिष्ठो भगवान् ऋषिः तं वयं वै समाहर्तुम् तं वयं वै समाहर्तुं क्रतुं शक्तः कथञ्चन क्रतुं शक्तः कथञ्चन बालिशस्त्वन्नरश्रेष्ठ बालिशस्त्वं नरश्रेष्ठ गम्यतां स्वपुरं पुनः गम्यतां स्वपुरं पुनः याजने भगवान् शक्तः याजने भगवान् शक्तः त्रैलोक्यस्यापि पार्थिव त्रैलोक्यस्यापि पार्थिव अवमानं कथं कर्तुम् अवमानं कथं कर्तुं तस्य शक्ष्यामहे वयम् तस्य सक्ष्यामहे वयम् शक्ष्या तस्य शक्ष्यामहे वयम् स इस् कमिंग शक्ष्या तस्य शक्ष्यामहे वयम् तेषां तद्वचनं श्रुत्वा तेषां तद्वचनं श्रुत्वा क्रोधपर्याकुलाक्षरम् ततस्त्रिशङ्कोर्वचनं श्रुत्वा क्रोधसमन्वितम् ऋषिपुत्रशतं राम राजानमिदमब्रवीत् प्रत्याख्यातोऽसि दुर्मेधः गुरुणा सत्यवादिना तं कथं समतिक्रम्य शाखान्तरमुपेयिवान् ईक्ष्वाकूणां हि सर्वेषां पुरोधाः परमागतिः न चातिक्रमितुं शक्यं वचनं सत्यवादिनः अशक्यमिति सोवाच वसिष्ठो भगवान् ऋषिः तं वयं वै समाहर्तुं क्रतुं शक्तः कथञ्चन बालिशस्त्वं नरश्रेष्ठ
गम्यतां स्वपुरं पुनः योने भगवान् शक्तः त्रैलोक्यस्यापि पार्थिव अवमानं कथं कर्तुं तस्य शक्ष्यामहे वयं तेषां तद्वचनं श्रुत्वा क्रोधपर्याकुलाक्षरम्. Thank you, Sajid. Filled with rage to hear the submission of Trishanku, O Rama, the 100 sons of sage Vasishtha forthwith replied to the king as follows. When you have been repulsed by your preceptor, sage Vasishtha, who always speaks the truth, O foolish king, how have you sought another patron, ignoring him? The family priest, sage Vasishtha, has been the greatest support of all the sons of Ikshvaku, and the word of that veracious sage cannot be set aside with impunity. How can we really venture to conduct a sacrifice which is celebrated and mighty sage Vasishtha has declared as something which cannot be undertaken? You are yet Uriel of understanding, O jewel among men. Return, therefore, to your capital. The supreme glorious Vasishtha is even capable of conducting the sacrifices of all the three worlds, O ruler of the earth. ततस्त्रिशङ्कोर्वचनं श्रुत्वा क्रोधसमन्वितं ऋषिपुत्रशतं राम राजानमिदमब्रवीत् प्रत्याख्यातोऽसि दुर्मेधः गुरुणा सत्यवादिना तं कथं समतिक्रम्य शाखान्तरमुपेयिवान् इक्ष्वाकूणां हि सर्वेषां पुरोधाः परमागतिः न चातिक्रमितुं शक्यं वचनं सत्यवादिनः अशक्यमिति सोवाच वसिष्ठो भगवान् ऋषिः तं वयं वै समाहर्तुं क्रतुं शक्तः कथञ्चन बालिशस्त्वं नरश्रेष्ठ गम्यतां स्वपुरं पुनः याजने भगवान् शक्तः त्रैलोक्यस्यापि पार्थिव. Read that together. Radhakrishnan for your next 6 verses. So first you will do the 3. We'll read the meaning, then we'll go for the 3. Saraja punarevaitan Raja punarevaidan idam vachanam abravit idam vajanam abravit pratyakhato bhagavata pratyakhyado bhagavada guruputraistathaiva hi guruputraistathaiva hi anyam gatim gamishyami anyam gadim gamishyami swasti vostu tapodhanaha swasti vostu tabodhanaha ऋषिपुत्रास्तु तच्छ्रुत्वा ऋषिपुत्रास्तु तच्छ्रुत्वा वाक्यं घोराभिसंहितम् वाक्यं घोराभिसंहितम् चेपुः परमसङ्क्रुद्धाः चेबुः परमसंक्रुद्धाः चण्डालत्वं गमिष्यसि चण्डालत्वं गमिष्यसि इत्युक्त्वा ते महात्मानः इत्युक्त्वा ते महात्मानः विविशुः स्वमाश्रमम् विविशुः स्वमाश्रमम् स राजा पुनरेवैतान् इदं वचनमब्रवीत् प्रत्याख्यातो भगवता गुरुपुत्रैस्तथैव हि अन्यां गतिं गमिष्यामि स्वस्ति वोस्तु तपोधनाः ऋषिपुत्रास्तु तच्छ्रुत्वा वाक्यं घोराभिसंहितम् शेबुः परमसंक्रुद्धाः चण्डालत्वं गमिष्यसि इत्युक्त्वा ते महात्मानः विविशुः स्वमाश्रमम्. How shall we
be able to offer indignity to him by embarking on a venture which has been declared by him as something which cannot be taken in hand. Hearing the aforesaid admonition of Vashishta's sons, couched as it was in words full of anger, the said king, however, once more made the following submission to them. I have actually been repulsed by the venerable Vasishtha, and even so by you, my preceptor's sons. I shall accordingly approach another patron. God bless you, O sages, rich in ascesis. Highly enraged to hear the aforesaid submission, revealing as it did his terrible design of disregarding Vasishtha and thereby courting disaster, Vasishtha's sons, for their part, cursed him in the following words: You shall descend to the state of a Chandala, an outcast of the lowest grade. Saying so, those exalted souls retired each to his own hermitage. Avamanan katham kartum tasya shakshiyamahe vayam teshan tadvachanam shrutva क्रोधपर्याकुलाक्षरं स राजा पुनरेवैतान् इदं वचनमब्रवीत् प्रत्याख्यातो भगवता गुरुपुत्रैस्तथैव हि अन्याङ्गतिं गमिष्यामि स्वस्ति वोस्तु तपोधनाः ऋषिपुत्रास्तु तच्छ्रुत्वा वाक्यं घोराभिसंहितं शेपुः परमसंक्रुद्धाः चण्डालत्वं गमिष्यसि इत्युक्त्वा ते महात्मानः विविशुस्वं स्वमाश्रमम्. Next 3. अथ रात्र्यां व्यतीतायाम् अथ रात्र्यां व्यतीतायां राजा चण्डालतां गतः राजा चण्डालतां गतः नीलवस्त्रधरो नीलः नीलवस्त्रधरो नीलः पुरुषोध्वस्तमूर्धजः पुरुषोद्वस्तमूर्धजः चित्तमाल्याङ्गरागश्च चित्तमाल्याङ्गरागश्च आयसाभरणोऽभवत् आयसाभरणोऽभवत् तं दृष्ट्वा मन्त्रिणः सर्वे तं दृष्ट्वा मन्त्रिणः सर्वे त्यज्य चण्डालरूपिणम् त्यज्य चण्डालरूपिणम् प्राद्रवन् सहिता राम प्राद्रवन् सहिता राम पौरायेस्यानुगामिनः पौरायेस्यानुगामिनः एको हि राजा काकुत्स्थ एको हि राजा काकुत्स्थ जगाम परमात्मवान् जगाम परमात्मवान् दह्यमानो दिवा अथ रात्र्यां व्यतीतायां राजा चण्डालतां गतः नीलवस्त्रधरो नीलः पुरुषोद्वस्तमूर्धजः चित्तमाल्याङ्गरागश्च आयसाभरणोऽभवत् तं दृष्ट्वा मन्त्रिणः सर्वे त्यज्य चण्डलरूपिणाम् प्राद्रवन् सहिता राम पौरायेस्यानुगामिनः एको हि राजा काकुत्स्थ जगाम परमात्मवान्. Thank you, Radha Krishnan ji. Shobha ji, for next 6, we'll do all together. दह्यमानो दिवारात्रम् दह्यमानो दिवारात्रम् विश्वामित्रं तपोधनम् विश्वामित्रं तपोधनम् विश्वामित्रस्तु तं दृष्ट्वा विश्वामित्रस्तु तं दृष्ट्वा राजानं विफलीकृतम् चण्डालरूपिणं राम
चण्डालरूपिणौ राम मुनिः कारुण्यमागतः मुनिः कारुण्यमागतः कारुण्यात् स महातेजाः कारुण्यात् स महातेजाः वाक्यं परमधार्मिकः वाक्यं परमधार्मिकः इदं जगाद भद्रन्ते इदं जगाद भद्रन्ते राजानं घोरदर्शनम् राजानं घोरदर्शनम् किमागमनकार्यन्ते किमागमनकार्यन्ते राजपुत्रमहाबल राजपुत्रमहाबल अयोध्याधिपते वीर अयोध्याधिपते वीर चापाच्चण्डालताङ्गतः शापाचण्डालतां गतः अब्रवीत् प्राञ्जलिर्वाक्यम् अथ I think that's another line. अथ Oh, yes, तद्वा yes, sorry. अथ तद्वाक्यमाकर्ण्य अथ तद्वाक्यमाकर्ण्य राजा चण्डालताङ्गतः राजा चण्डालतां गतः अब्रवीत् प्राञ्जलिर्वाक्यम् अब्रवीत् प्राञ्जलिर्वाक्यम् दीर्घ अब्रवीत् प्राञ्जलिर्वाक्यम् अब्रवीत् प्राञ्जलिर्वाक्यम् वाक्यज्ञो वाक्यकोविदम् वाक्यज्ञो वाक्यकोविदम् प्रत्याख्यातोऽस्मि गुरुणा प्रत्याख्यातोऽस्मि गुरुणा गुरुपुत्रैस्तथैव च गुरुपुत्रैस्तथैव च अनवाप्यैव तं कामम् अनवाप्यैव तं कामम् मया प्राप्तो विपर्ययः मया प्राप्तो विपर्ययः सशरीरो दिवं यायाम् सशरीरो दिवैयायाम् इति मे सौम्य दर्शन इति मे सौम्य दर्शन दह्यमानो दिवारात्रम् विश्वामित्रं तपोधनम् विश्वामित्रस्तु तं दृष्ट्वा राजानौ विफलीकृतम् चण्डालरूपिणौ राम मुनिः कारुण्यमागतः कारुण्यात् स महातेजाः वाक्यं परमधार्मिकः इदं जगाद भद्रन्ते राजानं घोरदर्शनम् किमागमनकार्यन्ते राजपुत्रमहाबल अयोध्याधिपते वीर शापाचण्डालतां गतः अथ तद्वाक्यमाकर्ण्य राजा चण्डालतां गतः अब्रवीत् प्राञ्जलिर्वाक्यम् वाक्यज्ञो वाक्यकोविदम् प्रत्याख्यातोऽस्मि गुरुणा गुरुपुत्रैस्तथैव च अनवाप्यैव तं कामम् मया प्राप्तो विपर्ययः सशरीरो दिवं यायाम् इति मे सौम्य दर्शन. Thank you, Shobhaji. It's always so sweet on ears, your chanting. As soon as the night passed, the king was reduced to the state of a Chandala. Turning black in complexion, he found himself clad in black, the very yellow silk wrapped around his loins having turned black, and his long hair fallen off. The garland decking his person having turned into garlands of flowers grown in crematorium, and the cosmetics with which it was anointed into a coat of ashes from the same unholy place,
and the gold and the bejeweled ornaments on his person having turned into those of iron. There is a asterisk mark. Let's see down. What is it? This shows that the varna or a grade of society in which one is born cannot be altered by mere change of avocation, as is now alleged by some modern critics. The change is brought about only by one's good or evil karma or by the will of another powerful soul, ordinarily in future life, but in exceptional circumstances, even in one's current life, as in the present case or in the case of Vishwamitra, will be shown hereafter. It further shows that such a change transforms not only one's appearances, but the very constituents of one's body. This was, however, clearly evidenced only at a time when the rules of Varnashrama were strictly followed and enforced by the ruling authority. Seeing him changed into the form of Chandala, all his counselors, as well as the citizens that followed him to the hermitages of his preceptor's sons, O Rama, ran away in a body, deserting him. Extremely self-possessed, though burning with agony day and night, O son of Kakutstha, the king went all alone to Vishwamitra, whose only wealth now was his asceticism. Vishwamitra, who was now living as a hermit, O Rama, was moved to pity at the very sight of the king, who had not only been frustrated about transformed into a Chandala. Out of compassion, the exceptionally glorious and supreme pious Vishwamitra spoke to the king, who had assumed the frightful aspect, as follows: May all be well with you. What is the object of your visit, O mighty prince, O valiant ruler of Ayodhya, reduced as you are to the state of a Chandala through a curse? Hearing the question of Vishwamitra, the king, who knew the art of speaking, even though reduced to the state of Chandala, forthwith spoke as follows with folded hands to Vishwamitra, who was a master of expression. I have been repulsed by my preceptor sage Vasishtha, and even so by my preceptor's sons. अथरात्र्यां व्यतीतायां राजा चण्डालताङ्गतः नीलवस्त्रधरो नीलः पुरुषोध्वस्तमूर्धजः चित्यमाल्याङ्गरागश्च आयसाभरणोऽभवत् तं दृष्ट्वा मन्त्रिणः सर्वे त्यज्य चण्डालरूपिणं प्राद्रवन् सहिता राम पौरायेस्यानुगामिनः एको हि राजा काकुत्स्थ जगाम परमात्मवान् गह्यमानो दिवारात्रं विश्वामित्रं तपोधनं विश्वामित्रस्तु तं दृष्ट्वा राजानं विफलीकृतं चण्डालरूपिणौ राम मुनिः कारुण्यमागतः कारुण्यात् स महातेजाः वाक्यं परमधार्मिकः इदं जगाद भद्रन्ते राजानं घोरदर्शनं किमागमनकार्यन्ते राजपुत्र महाबल अयोध्याधिपते वीर शापात् चण्डालताङ्गतः अथ तद्वाक्यमाकर्ण्य राजा चण्डालताङ्गतः अब्रवीत् प्राञ्जलिर्वाक्यं वाक्यज्ञो वाक्यकोविदं प्रत्याख्यातोऽस्मि गुरुणा गुरुपुत्रैस्तथैव च. Last 6 Letaji. मया चेष्टं क्रतुशतम् मया चेष्टं क्रतुशतम् मया चेष्टं क्रतुशतम् तच्च नावाप्यते फलम् अनृतन्नोक्तपूर्वं मे न च वक्ष्ये कदाचन कृच्छ्रेष्वपि गतः सौम्य क्षत्रधर्मेण ते शपे यज्ञैर्बहुविधैरिष्टम् प्रजाधर्मेण पालिताः गुरुवश्च महात्मानः गुर
गुरवश्च महात्मानः शीलवृत्तेन तोषिताः शीलवृत्तेन तोषिताः धर्मे प्रयतमानस्य धर्मे प्रयतमानस्य यज्ञं चाहर्तुमिच्छतः यज्ञं चाहर्तुमिच्छतः परितोषं न गच्छन्ति परितोषं न गच्छन्ति पुरवो मुनिपुङ्गव गुरवो मुनिपुङ्गव दैवमेव परं मन्ये दैवमेव परं मन्ये पौरुषं तु निरर्थकम् पौरुषं तु निरर्थकम् दैवेनाक्रम्यते सर्वम् दैवेनाक्रम्यते सर्वम् दैवं हि परमागतिः दैवं हि परमा गतिः तस्य मे परमार्थस्य तस्य मे परमार्थस्य प्रसादमभिकाङ्क्षतः प्रसादमभिकाङ्क्षतः कर्तुमर्हसि भद्रन्ते कर्तुमर्हसि भद्रन्ते कर्तुमर्हसि भद्रन्ते कर्तुमर्हसि भद्रन्ते दैवोपहत कर्मणः दैवोपहत कर्मणः नान्यां गतिं गमिष्यामि नान्यां गतिं गमिष्यामि नान्यच्छरणमस्ति मे नान्यच्छरणमस्ति मे दैवं पुरुषकारेण दैवं पुरुषकारेण निवर्तयितुमर्हसि निवर्तयितुमर्हसि ॐ तत्सत् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये वाल्मीकिये आदिकाव्ये बालकाण्डेष्टपञ्चाशः सर्गः हरि ओम् तत्सत् बालकाण्डेष्टपञ्चाशः सर्गः हरि ओम् तत्सत् मया चेष्टं क्रतुशतं तच्च नावाप्यते फलम् अनृतं नोक्तपूर्वं मे न च वक्ष्ये कदाचन कृच्छ्रेष्वपि गतः सौम्य क्षत्रधर्मेण ते शपे यज्ञैर्बहुविधैरिष्टं प्रजाधर्मेण पालिताः गुरवश्च महात्मानः शीलवृत्तेन तोषिताः धर्मे प्रयतमानस्य यज्ञं चाहुर्तमिच्छतः परितोषं न गच्छन्ति गुरवो मुनिपुङ्गव दैवमेव परं मन्ये पौरुषं तु निरर्थकम् दैवेनाक्रम्यते सर्वं दैवं हि परमागतिः तस्य मे परमार्थस्य प्रसादमभिकाङ्क्षतः कर्तुमर्हसि भद्रन्ते दैवोपहत कर्मणः नान्यां गतिं गमिष्यामि नान्यच्छरणमस्ति मे दैवं पुरुषकारेण निवर्तयितुमर्हसि ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डेष्टपञ्चाशः सर्गः हरि ओम् तत्सत्. Thank you, Lataji. Even without attaining that object of my desire, a contrary result has been met with by me. In fact, 100 sacrifices were intended to be performed by me in order that I might ascend bodily to heaven.
O sage of pleasing aspect. But neither is that consummation in the shape of my being able to perform 100 sacrifices attained by me, nor the reward sought by me in the shape of my being translated to heaven. No truth has ever been uttered by me in the past, nor shall I ever tell a lie in future, even when reduced to straits. O good sir, I swear by my allegiance to the duties of a Kshatriya. Worship has been offered by me to God through sacrificial performances of various kinds, and people have been governed with righteousness. Nay, the elders, no less than exalted souls, have been gratified through my good qualities and right conduct. My preceptors, however, did not derive satisfaction through me, even though I strove hard in the cause of righteousness and sought to undertake a sacrifice in order to be able to attain to heaven in my physical body. O jewel among the sages, I therefore reckon fate alone as supreme and personal effort as of no avail when matched against fate. Everything else is thrown into the background by fate. Indeed, destiny is the highest refuge. Be pleased, therefore, to extend your grace to me, who long for it, sore afflicted as I am, all my effort having been counteracted by an evil destiny. May God bless you. I seek no other shelter. In fact, there is no other asylum for me. Be good enough to avert my evil destiny through personal effort. Thus ends the canto 58 in the Balakanda of the glorious Ramayana of Valmiki, the work of a Rishi and the oldest epic. अनवाप्यैव तं कामं मया प्राप्तो विपर्ययः सशरीरो दिवैयाय इति मे सौम्य दर्शन मया चेष्टं क्रतुशतं तच्च नावाप्यते फलम् अनृतन्नोक्तपूर्वं मे न च वक्ष्ये कदाचन कृच्छ्रेष्वपि गतः सौम्य क्षतधर्मे कृच्छ्रेष्वपि गतः सौम्य क्षत्रधर्मेण ते शपे यज्ञैर्बहुविधैरिष्टं प्रजाधर्मेण पालिताः गुरवश्च महात्मानः शीलवृत्तेन तोषिताः धर्मे प्रयतमानस्य यज्ञं चाहर्तुमिच्छतः परितोषन्न गच्छन्ति गुरवो मुनिपुङ्गव दैवमेव परं मन्ये पौरुषन्तु निरर्थकम् दैवेनाक्रम्यते सर्वं दैवं हि परमागतिः तस्य मे परमार्थस्य प्रसादमभिकाङ्क्षतः कर्तुमर्हसि भद्रन्ते दैवोपहत कर्मणः नान्यां गतिं गमिष्यामि नान्यच्छरणमस्ति मे दैवं पुरुषकारेण निवर्तयितुमर्हसि ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिहे आदिकाव्ये बालकाण्डे 58 सर्गः हरि ओम् तत्सत् श्री सीतारामचन्द्रार्पणमस्तु everyone, with Lord's grace, we have completed comfortably 2 chapters. We'll not start the 3rd one. We'll wait for the next week for a change. Let us start daily Gita on time. And I think to the sargas we should be able to somehow keep. How feasible it is for you all to join half an hour early? Is there any other class happening? Varshaji, I know, those who can, let them join. But Mahabharat finishes also 6:30. There's just 1 hour to quickly. Okay. But it's okay. If others are joining, it's perfectly all right. No. We'll stick to it. It's okay. No problem. No. Because already even that, I had to start my kitchen duty and just listen. No problem. No. Sorry, Varshaji. No. Please don't say sorry. We are already stretching maximum. So don't please feel it's sorry. Really good. Nice. Yeah, don't feel sorry. We have chosen big texts. One side Bhagavatam, one side Ramayana, one side Mahabharata. So yeah, which is, and then above all, then all those memorizations. It's okay. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadahya Purnamevavashishyate Om Shanti Shanti Shanti
Harihi Om. Shri Gurubhyo Namaha. Harihi Om. Shri Sita Ramachandrarpanamastu. Hari Om, everyone. Thank you for joining. We'll see what is Trishanku Avastha in next week and continue with the topic. Hari Om. Thank you. Thank you. Hari Om, Hari Om, Ashwati. Varsha. Thank you so Hari much. Hari Om, Lakshmi. Good to see you. I was listening. Hari I Om, did not Ashwati. want to Thank join you. chanting because my book, there is a slight differences in what you're chanting versus my book. So every time I have to make corrections. So, but it is beautiful to just listen. I was just going to throw one sentence out there. Sorry to keep everyone. In our the monthly rituals that we're doing for my mother-in-law, one of the things that we cook, they tell us that Vishwamitra Srishti, we should not be cooking those. And it comes from this Trishanku Swargam conversation, actually. When he sends Trishanku through the Swargam and he creates that one special place for him, that's where he created all these vegetables, apparently. And that's the, I don't know if it's a folklore or whatever, but I'm excited to see the next few chapters to see what comes in there. Awesome. So what vegetables you don't cook then? So all the brinjal is not to be used. We're not to use, of course, onion, potato. All these are not to be used. At the only the few ones that we have, we can use this chamber. You know chamber, right? Yes. We use 100% chamber, and spinach is also not to be used because that's a Trishanku Vishwamitra Srishti. So we do tori is used. What's the other one? Three. There are only like 4 or 5 vegetables that we can use. So I rotate them. Karela is used. So yeah. So there are like 5 or 6. It's very interesting. Only ginger. You can only use mango. All of these, and you cannot use powdered chilies. You have to make the powder right away. You can use fresh green chilies and also and no, you can even in when you put the tadka, you can't use jeera. Coriander is not to be used. So it's just different. Yes. Good. Very nice to hear this. Good you chipped in with all this. Hopefully it comes over here, the references. What I all hope you so. have Let's done. see. It could be just folk, how they use it in the families. But yeah, I'm excited. And just to let you know, I know you're doing all these classes. Continue them though, because I'm not joining often, but I'm able to kind of keep that focus saying, oh, Varsha is continuing this. So I have to take some time out of my day and read them. So thank you so much for that. My pleasure. But see, it's happening, even I'm participating. So he's making it happen and we are holding him. We're trying to stretch. See, we have stretched that memorization of Narayana to what level. It's again happening, right? None of us have done it before and we are just experimenting. Mahabharat se comfortably from 1 hour, we made it 1.5 hours. Now it is going 2 hours and today it was 2 hours, 15 minutes to complete the last 7 shlokas. But again, this is not planned and it is happening. So we have to just flow. He will make some space. See, when we have taken bigger sankalpa, that bigger sacrifice will come automatically, or that urge to, do it. So it will Yeah, happen. your videos are on 2 speed for me when I'm reading the books. I put it on speed of 2 and then follow that with my book. So when I'm But you catching up. volunteer, even if the words are different, you follow in your book of what words you have. That's also okay. Like how Okay. Balama does. She chants with what is there in her book. So that's okay. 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 All right. Thank you. Thank you very much. Verse Thank 20, you. verse 20, that krichre came here. Krichre, the same word in Narayanam. And That's why I respond. Sajivji got it, is it? It's scripture, very tough, very difficult. Okay. Hari Om. Hari Om, everyone. Thank you for Hari Om. joining. Hari Om. Thank you. Thank you.